सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन कृषिकः तरुणः कञ्चित् आचार्यम् उपसर्प्य अपृच्छत्, श्रीमन्, मम गृहे मम विवाहं चिन्तयन्तः सन्ति। मया बह्व्यः कन्याः दृष्टाः, तासु कापि मम तृप्तये न जाता। इदानीं किं क्रियेत मया इति। तदा गुरुः उक्तवान्, तद् अनन्तरं वदिष्यामि। आदौ भवता उत्कृष्टं बृहदाकारकम् आम्रफलम् एकम् अन्विष्य आनेतव्यम्। पूर्वं यत्र गतं तत्स्थलं प्रति न प्रत्यागन्तव्यम् अन्वेषणाय इति तु नियमः। एतदङ्गीकृत्य तरुणः आश्रमतः निर्गतवान्। एकस्यां वाटिकायाम् आम्रफलानि आसन्, तानि उत्कृष्टानि आसनपि। अग्रे इतोपि उत्कृष्टानि प्राप्येरन् इति विचिन्त्य सः ततः अग्रे अगच्छत्। बहुत्र अटनादपि आदौ यद् उत्कृष्टं फलं दृष्टं तादृशं न उपलब्धम्। अन्ते सः विषादेन प्रत्यागतवान्। तस्य अनुभवं श्रुत्वा गुरुः अवदत्, अग्रे उत्तमं प्राप्येत इति धिया फलम् अन्विष्टवता भवता अन्ते प्राप्तः तु विषादः एव। एवं मा भवतु कन्यान्वेषणविषये। एवं तर्हि मातापितरौ यां सूचयेतां तामेव चिन्तनं विना परिणयेयं किमहम् इति पृष्टवान् तरुणः। उत्तमं यावनलधान्यगुच्छम् अन्विष्य आनाय तावत्। ततः भवतः प्रश्नस्य उत्तरं वदिष्यामि अहम् इति अवदत् गुरुः। ततः निर्गतः तरुणः अल्पे एव काले एकं यावानलधान्यगुच्छं स्वीकृत्य आगतवान्। एतदेव किमर्थम् आनीतं भवता? गुरुः अपृच्छत्। पूर्वतनी मूर्खता आचरिता न भवेत् इति विचिन्त्य यत् उत्कृष्टतया दृष्टं तदेव आनीतं मया। साधुकृतं, रिक्तहस्ततया आगमनात् अपि एतद्वरमेव, गुरुः अवदत्। गुरुवर्या, मार्गद्वयस्यापि आन्तर्यं ज्ञातं मया। विवाहानन्तरं कौटुम्बिकजीवनम् आनन्ददायकं भवेत् इति मम अपेक्षा। एतदर्थं किं क्रियेत? परस्परावगमनात्, परस्परप्रीतिदानात् च कौटुम्बिकं जीवनं सन्तोषमयं भवेत्। अन्वेषणम् अन्यत्, सन्तोषेण स्थितिः अन्या। ज्येष्ठाः परस्परावगमनात्, परस्परप्रीतिदानात् च कौटुम्बिकं जीवनं सन्तोषमयं भवेत्। अन्वेषणम् अन्यत्, सन्तोषेण स्थितिः अन्या। ज्येष्ठाः कुलशीलगुणरूपादिकं दृष्ट्वा यां चिनुयुः तां परिणीय तस्यै प्रीतिं दत्त्वा परस्परम् अवगत्य जीवनं क्रियताम्, ततः मङ्गलं भविष्यति इति अवबोधयत् गुरुः।